इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसाद उपाध्यायः। आदौ मुख्य वार्ताः। उच्चतमन्यायालयस्य संविधानपीठेन निर्णीतं यत् बृहत्तरपीठस्य न्यायाधीशैः प्रदत्त निर्णयाधारेण निर्णयः मान्यः भविष्यति। स्वास्थ्यमन्त्री मनसुख मंडाविया उक्तवान् यत् प्रधानमन्त्री नरेन्द्रमोदिनः नेतृत्वे प्रशासनेन स्वास्थ्यबीमाकरणक्षेत्रे उल्लेखनीया वृद्धिः कृतास्ति। कृषिमन्त्रिणा नरेन्द्रसिंहतोमरेण उक्तं यत् प्रशासनं सर्वेभ्यः भोजनं पोषणं च सुनिश्चेतुं प्रतिबद्धः अस्ति। अमरीकी राष्ट्रपतिना उक्तं यत् चीनराष्ट्रं ताइवानराष्ट्रं प्रति प्रहरति तर्हि अमरीकीसेनया ताइवानराष्ट्रं रक्षिष्यते। अपि च किर्गिजस्तान ताजिकिस्तानयोर्मध्ये संजाते संघर्षे चतुर्णवतिजनाः निहताः, शताधिकाश्च व्रणिताः। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधं अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। उच्चतमन्यायालयस्य संविधानपीठेन निर्णीतं यत् बृहत्तरपीठस्य न्यायाधीशैः प्रदत्त निर्णयाधारेण निर्णयः मान्यः भविष्यति। न्यायालयः मन्यते यत् पञ्च न्यायाधीशानां सर्वसम्मत्या प्रदत्त निर्णयस्य तुलनायां सप्त न्यायाधीशानां पीठस्य 4:3 इत्यनुपातिकेन बहुमतेन प्रदत्त निर्णयं मान्यं भविष्यति। शीर्ष न्यायालयस्य न्यायमूर्तिः इन्द्रा बैनर्जी, हेमन्तगुप्ता, सूर्यकान्त इत्यादीनां प्रभृतीनां संविधानपीठेन त्रिमूर्ति फ्रैग्नेंसेज प्राइवेट लिमिटेड इति प्रकरणे निर्णयोऽयं प्रदत्तः। स्वास्थ्यमन्त्री मनसुख मंडाविया उक्तवान् यत् प्रधानमन्त्री नरेन्द्रमोदिनः नेतृत्वे प्रशासनेन स्वास्थ्य बीमा इति क्षेत्रे उल्लेखनीया वृद्धिः कृतास्ति। मंडाविया एकेन ट्वीट सन्देशमाध्यमेन उक्तवान् यत् राष्ट्रिय स्वास्थ्य लेखानुमानैः ज्ञायते यत् प्रशासनं वित्तपोषित स्वास्थ्य बीमा इत्यस्मिन् व्यये 14.2 सहस्रतम वर्षानन्तरं 67.1% वृद्धिः समजायत। सः उक्तवान् यत् प्रशासनं सर्वेभ्यः स्वास्थ्य बीमा सुनिश्चेतुं कार्यं करोति। 14.2 सहस्रतमे वर्षे स्वास्थ्य बीमा व्ययः 4.25 सहस्रकोटितोऽधिकरूप्यकाणाम् आसीत्, यः संवर्ध्य 18.2 सहस्र 19.2 सहस्रतमे वर्षे प्रायशः 12.5 सहस्रकोटिअधिकरूप्यकाणाम् अभवत्। कृषिमन्त्रिणा नरेन्द्रसिंहतोमरेण उक्तं यत् प्रशासनं सर्वेभ्यः भोजनं पोषणं च सुनिश्चेतुं प्रतिबद्धः अस्ति। अद्य नवदिल्ल्यां खाद्य कृषिभ्यां वनस्पति आनुवांशिक संसाधनानां अन्ताराष्ट्रिय सन्धेः शासकीय निकायस्य नवम सत्रं सम्बोधयन् कृषिमन्त्री अवदत् यत् एतस्याः सन्धेः मुख्योद्देश्यं शस्य विविधकरणे कृषकेभ्यः स्थानीय समुदायेभ्यश्च मान्यता प्रदानम् अस्ति। अस्मिन्नवसरे सः खाद्य सुरक्षां सुनिश्चेतुं कृषकाणां योगदानस्यापि उल्लेखम् अकरोत्। अस्माकं वार्ताहरेण निगदितं यत् 6-दिवसीयो अस्मिन् कार्यक्रमे विविधराष्ट्राणां प्रमुखवैज्ञानिकाः, विशेषज्ञाः, प्रतिनिधयः च भागं गृह्णन्तः सन्ति। कार्यक्रमानन्तरं जलवायोः अनुकूलशस्यप्रजातीनां विकासे चर्चा, वनस्पतेः आनुवांशिक संसाधनेषु वैज्ञानिकज्ञानस्य आदानं प्रदानं, शस्य उत्पादनवृद्धये उत्पादकता अभिवर्धनविषये च चर्चा भविष्यति। संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। अमरीकी राष्ट्रपतिना उक्तं यत् यदि चीनराष्ट्रं ताइवानराष्ट्रं प्रति प्रहरति तर्हि अमरीकीसेनया ताइवानराष्ट्रं रक्षिष्यते।
एकेन वार्ता समूहेन सह साक्षात्कारे श्री बाइडेन इत्यनेन उक्तं यत् अमेरिका ताइवान राष्ट्रस्य समर्थनं न करोति अपितु चीन नीत्याः एव समर्थनं करोति। अपि च व्हाइट हाउस इत्यस्य अधिकारिभिः निगदितं यत् ताइवान राष्ट्रं प्रति अमेरिकायाः नीत्यां किमपि परिवर्तनं नास्ति। अमेरिकी संसद अध्यक्षायाः नैन्सी पेलोसी इत्यस्याः विगत मासे ताइवान राष्ट्रस्य ताइपेई यात्रायाः अनन्तरं चीन अमेरिकयोः संघर्षे वृद्धिः अभवत्। किर्गिजस्तान ताजिकिस्तानयोर्मध्ये संजाते संघर्षे 94 जनाः निहताः, संघर्षेऽस्मिन् शताधिकाश्च व्रणिताः। किर्गिजस्तान देशेन रविवासरे प्रोक्तं यत् तस्य इतोऽपि 13 जनाः निहताः, आहत्य 61 जनाः मृत्युमुपगताः सन्ति। तत्रैव ताजिकिस्तान देशस्य अपि 35 नागरिकाः पञ्चत्वमुपगताः, 20 आहताः सन्ति। उभयोर्देशयोर्मध्ये बुधवासरे संघर्षः आरब्धः, अनन्तरं शुक्रवासरे उभयोर्देशयोर्मध्ये संघर्षविरामाय सहमतिः संजाता आसीत्। उभाभ्यां देशाभ्याम् एतेषु संघर्षेषु विभिन्नानां शस्त्रास्त्राणां प्रयोगस्य आरोपः आरोपितः आसीत्। सर्वोच्चन्यायालयः अद्य जम्मूकश्मीरे कश्मीरीपण्डितानां पलायनस्य तेषां हत्यायाः च प्रसंगे एकेन विशेषनिरीक्षणदलेन पुनर्निरीक्षणाय कृतावेदनम् अस्वीकृतम्। इयं याचिका आशुतोष टप्लु द्वारा पञ्जीकृता आसीत्, यस्य पिता टीकालाल टप्लु 33 वर्षपूर्वं श्रीनगरे जम्मूकश्मीर लिबरेशन फ्रंट इत्यस्य आततायिभिः मारितः आसीत्। तस्य हत्यायाः पश्चात् कश्मीरे कश्मीरीपण्डितनेतॄणां कार्यकर्तॄणां च लक्षितहत्यायाः एका श्रृंखला आरब्धा। 89-90 वर्षे कश्मीरीपण्डिताः पलायनं प्रारभन्। शीर्षन्यायालयः याचिकाकर्त्रे पुनरावेदनेन सह विधिषु अन्यविकल्पान् प्रति विचाराय निर्दिष्टवान्। भारतीय जनता पार्टीति दलस्य प्रदेशाध्यक्षेण आदेश कुमार गुप्ता इत्यनेन दिल्ली वक्फ बोर्ड इत्यस्मिन् वृत्त्यावेदने कथिततया अनियमितताभिः सम्बद्धे एकस्मिन् प्रकरणे आम आदमी पार्टीति दलस्य विधायकः अमानुतुल्ला खानस्य निग्रहणे अरविन्द केजरीवालः लक्ष्यीकृतः वर्तते। अद्य नवदिल्ल्यां वार्ताहरैः सह भाषमाणः आदेश कुमारः प्रत्यारोपयन् उक्तवान् यत् आम आदमी पार्टीति दलं केवलं भ्रष्टान् जनान् एव विधायकाः विदधाति। तेन फतेहपुरी मस्जिदे धनाय एकं प्राथमिक विद्यालयं कथिततया पिधाय तत्र आपणानां उद्घाटनानुमतिः प्रदत्ता अस्तीति विषये दिल्ली प्रशासनस्य आलोचना कृता। तेन विधायकस्य अमानुतुल्ला खानस्य दैनन्दिन्याः उल्लेखपुरस्सरं तस्य आततायी समूहैः सह सम्बन्धस्य अपि आरोपः आरोपितः अस्ति। ईरान राष्ट्रे हिजाब इत्याख्यं मुखावरणं प्रति कठोर नियमानां उल्लंघन प्रसंगे 22-वर्षीयां युवतीं निग्रहणं कृत्वा कथितरूपेण ईरान आरक्षिभिः प्रताडिता, तदनन्तरं च सा युवती शुक्रवासरे मृता। तत्पश्चात् अन्तर्जालीय माध्यमेन ईराने एतं प्रकरणं प्रति जनैः विरोधः प्रदर्शितः। अपि च ईरान राष्ट्रे ईरानी महिलाभिः स्वीय अन्तर्जालीय लघुचलचित्रैः विरोधः प्रदर्शितः, यस्मिन् लघुचित्रे स्वीय केशकर्तनं हिजाब इत्याख्यस्य उल्लंघनं च द्रष्टुं शक्यते। अन्ते मुख्यवार्ताः पुनरेकवारम्। उच्चतम न्यायालयस्य संविधानपीठेन निर्णीतं यत् बृहत्तरपीठस्य न्यायाधीशैः प्रदत्त निर्णयाधारेण निर्णयः मान्यः भविष्यति। स्वास्थ्यमन्त्री मनसुख मंडाविया उक्तवान् यत् प्रधानमन्त्री नरेन्द्रमोदिनः नेतृत्वे प्रशासनेन स्वास्थ्यबीमाकरणक्षेत्रे उल्लेखनीया वृद्धिः कृतास्ति। कृषिमन्त्रिणा नरेन्द्रसिंह तोमरेण उक्तं यत् प्रशासनं सर्वेभ्यः भोजनं पोषणं च सुनिश्चेतुं प्रतिबद्धः अस्ति। अमेरिकी राष्ट्रपतिना उक्तं यत् यदि चीन राष्ट्रं ताइवान राष्ट्रं प्रति प्रहरति तर्हि अमेरिकी सेनया ताइवान राष्ट्रं रक्षिष्यते। अपि च किर्गिजस्तान ताजिकिस्तानयोर्मध्ये संजाते संघर्षे 94 जनाः निहताः, शताधिकाश्च व्रणिताः। संघर्षेऽस्मिन् शताधिकाश्च व्रणिताः। किर्गिजस्तान देशेन रविवासरे प्रोक्तं यत् तस्य इतोऽपि 13 जनाः निहताः, आहत्य 61 जनाः मृत्युमुपगताः सन्ति। इति वार्ताः।